हरि ओम् नमः सर्वेभ्यः। अद्य श्रीमद्भगवद्गीतायाः 18 दिनम्। अत्र द्वितीय अध्यायस्य 9. श्लोकः। सञ्जय उवाच एवम् उक्त्वा ऋषिकेशम् गुडाकेशः परन्तप नायोत्स्य इति गोविन्दम् उक्त्वा तूष्णीम् बभूवः। अत्र पदच्छेदः। सञ्जयः उवाच एवम् उक्त्वा ऋषिकेशम् गुडाकेशः परन्तप न योत्स्ये इति गोविन्दम् उक्त्वा तूष्णीम् बभूवः। अत्र सञ्जयः उवाच सरलं वाक्यम्। अत्र पुनः विसर्गस्य लोपः, अत्र सन्धिविषयं पश्यामः चेत् तत् विसर्गस्य लोपः दृश्यते। अनन्तरं ऋषिकेशं गुडाकेशः तत्र सवर्ण अनुस्वारसन्धिः। पुनः न योत्स्ये इति इत्यत्र यान्तावान्त आदेशसन्धिः भवति, अयादेशः। पुनः यकारस्य लोपः तत्र कृतः, अतः योत्स्य इति रूपम्। पुनः गोविन्दम् उक्त्वा तूष्णीं बभूव इत्यत्र अनुस्वारसन्धिः। अत्र तावानेव सन्धिविषयः। पुनः तत्र पदपरिचयम् इत्यत्र ऋषिकेशः इत्यत्र विवरणम् अस्माभिः पूर्वं दृष्टम्। ऋषिकानाम् ईशः इति ऋषिकेशः, अत्र इन्द्रियाणाम् ईशः इति ऋषिकेशः इति तत्र अर्थः। पुनः गुडाकेशः इत्यत्र गुडाकायाः ईशः इति गुडाकेशः इत्युक्ते यस्य आलस्यं नास्ति, यस्य निद्रायाः नियन्त्रणं येन कृतं सः गुडाकेशः इति उच्यते। अर्जुनस्य अपरं नाम। ऋषिकेशः इत्येतत् कृष्णस्य अपरं नाम। अनन्तरं परन्तपः इत्यत्र एतत्तु धृतराष्ट्रस्य विशेषणं भवति। हे परन्तप, अत्र सञ्जयः वदति हे परन्तप। अनन्तरं श्लोकः। अत्र परन्तपः इत्येतत् परान् तापयति इति परन्तपः। सो तस्य धीरत्वं तत्र दर्श्यते। अत्र पुनः धृतराष्ट्रस्य बलवत्वं तत्र दर्श्यते इति ज्ञेयम्। पुनः अत्र क्वचित् तत्र पाठभेदः अपि दृश्यते, यत्र परन्तपः इत्यपि दृश्यते, विसर्गसहितं पदमपि दृश्यते। तदपि समीचीनमेव भवति। तेन तत्र अन्वयः गुडाकेशेन भवति। अत्र परन्तपः गुडाकेशः इति अन्वयः तत्र तदानीं भवति। तदपि समीचीनमेव। अत्र अर्जुनः परन्तपः अस्ति, तथा गुडाकेशः अपि अस्ति इत्यपि अन्वयः समीचीनः वर्तते। तथा परन्तप इति सम्बोधनारूपेणापि तत्र अन्वयः समीचीनः वर्तते। अत्र सम्बोधन रूपप्रयोगे तत्र धृतराष्ट्रस्य नाम भवति, अपरत्र अर्जुनस्य भवति। अस्तु, अनन्तरं तत्र योत्स्ये इत्येतत् पुनः युद्ध धातोः लृट् लकाररूपं भविष्यत्कालप्रयोगः। अत्र उत्तमपुरुष एकवचनान्तं रूपं न योत्स्ये इति इट् मीन्स् ऐ विल् नाट् फैट् इति अर्थः। अग्रे पुनः तूष्णीम् एतत् मौनम् इति अर्थः। अनन्तरं बभूव इत्येतद् लिट् लकाररूपं भूधातोः भूतकालार्थे बभूव इति रूपम्। अनन्तरं हा इति अव्ययम्, एतद् वस्तुतः पादपूरणार्थम् इति उच्यते। अत्र वाक्यालङ्कारः इति क्वचित् दृश्यते। हेति वाक्यालङ्कारे इति उक्तम्। अत्र न कोऽपि अर्थः तत्र विद्यते, परन्तु अत्र वाक्य पदपूरणार्थं तत् पादपूरणार्थं तत्र हा इति तत्र दृष्टम्। अस्तु, अग्रे अन्वयं पश्यामः चेत् तत्र हे परन्तप, सञ्जयः वदति हे परन्तप। अत्र बभूव इति क्रियापदम्। अत्र कः बभूव
इति चेत् तत्र गुडाकेशः बभूव। कथं बभूव? गुडाकेशः तूष्णीं बभूव। he became silent इति अर्थः, quiet or silent. So गुडाकेशः किं कृत्वा तूष्णीं बभूव? न योत्स्ये इति गोविन्दम् उक्त्वा तूष्णीं बभूव. After telling to Govindam that I will not fight, the Arjuna, the Gudakesha, became silent. So तावनमत्र अर्थः. पुनः कीदृशः गुडाकेशः इति चेत् ऋषिकेशम् एवम् उक्त्वा गुडाकेशः तूष्णीं बभूव. एवं नाम अत्र ऋषिकेशं ऋषिकेशम् उक्त्वा गुडाकेशः तूष्णीं बभूव. ऋषिकेशं किम् उक्तवान्? अत्र ऋषिकेशं प्रति एवम् उक्तवान्. एवं नाम अत्र पूर्वं पञ्चश्लोकाः सन्ति खलु. पञ्चश्लोकेषु यद्यद् उक्तं तत्सर्वं तादृशम् उक्त्वा अर्जुनः ऋषिकेशं प्रति पुनः न योत्स्य इति तमेव ऋषिकेशं प्रति गोविन्दं प्रति उक्त्वा तूष्णीं बभूव इति तत्र अर्थः. द्वितीयाध्यायस्य 10मः श्लोकः. तमुवाच ऋषिकेशः प्रहसन्निव भारत सेनयोरुभयोर्मध्ये उषीदन्तम् इदं वचः. अत्र पदच्छेदः. तम् उवाच ऋषिकेशः प्रहसन् इव भारत सेनयोः उभयोः मध्ये विषीदन्तम् इदं वचः. अत्र सन्धिं पश्यामश्चेत् प्रहसन्निव अत्र नमुडागमसन्धिः भवति. पुनः नकारस्य आदेशत्वं. अतः प्रहसन्निव अत्र नकारद्वयं भवति. भारत सेनयोः उभयोः. पुनः सेनयोः उभयोः विसर्गस्य रेफादेशत्वं. पुनः उभयोः मध्ये पुनः तत्रापि रेफादेशः. विषीदन्तम् इदं वचः. इदं वचः तत्र अनुस्वारसन्धिः. पुनः विषीदन्तम् इत्य पदपरिचयं पश्यामः चेत् तत्र ऋषिकेशशब्दस्य अर्थं जानीमः. प्रहसन् इत्येतद् हस्तातोः प्रउत्सर्गपूर्वकः हस्तातोः शत्रुप्रत्ययान्तरूपम्. एतद् ऋषिकेशशब्दस्य विशेषणम्. एतद् असनं कुर्वन् अस्ति यः प्रहसति सः इति सः प्रहसन् इति उच्यते. पुनः सेनयोः उभयोः मध्ये विषीदन्तम् अत्रापि शत्रान्तं रूपं सीद्धातोः पि उपसर्गपूर्वकः सीद्धातोः शत्रान्तं रूपं द्वितीयाविभक्तौ इत्येतत् दृश्यते. पुनः अत्र अन्वयं पश्यामः चेत् हे भारत. अत्र हे भारत इत्येतद् एतद् सञ्जयस्य वचनम् इति कारणेन अत्र भारत इत्येतत् धृतराष्ट्रस्य नाम. हे भारत, हे धृतराष्ट्र. ततः परं सः वदति उवाच इति मुख्यक्रियापदम्. कः उवाच? ऋषिकेशः उवाच. ऋषिकेश टोल्ड. किम् उवाच? इदं वचः उवाच. He told this statement or these sentences. अत्र वचः इति एकवचनं, परन्तु अग्रे यद्यद् उच्यमानं भवति कृष्णेन तत्सर्वं वचः एव तत्र एकवचनेन तत्र सम्बोधितम्. अतः इदं वचः उवाच ऋषिकेशः. कं प्रति अथवा कस्मै उवाच? तं विषीदन्तम् अर्जुनम् इदं वचः उवाच. That sorrowful Arjuna, to that sorrowful Arjuna, he told these statements or this sentence or this vachana. कुत्र उवाच? उभयोः सेनयोः मध्ये, between both the armies. अनन्तरं कथम् उवाच? प्रहसन् इव. अत्र प्रहसन् अथवा वस्तुतः प्रा उपसर्गः प्रकर्षेण इति अर्थः भवति. अत्र प्रहसन् इत्यत्र प्रकर्षेण इति न भवति.
अत्र मन्दम् अथवा मन्दं न अत्र स्मयः इत्यस्मिन् अर्थे प्रहसशब्दः भवति ए स्मैल् स्लैट् स्मैल् तथा अर्थः भवति सो ऋषिकेश in the middle of both the armies to the sad Arjuna he told this sentence with a very light smile so tatha artha bhavati. So there is nothing much to understand here. It is a straightforward, simple shloka. But the thing here is, the special about this shloka is, this is the just introduction to Krishna's Upadesha by Sanjaya. That's a special thing. And other one is, Atreva Shankara Bhashyasya Arambha api bhavati. एतावत् पर्यन्तं शङ्कराचार्यस्य भाषणं न भवति अत्र व्याख्यानं न भवति अस्मात् श्लोकात् आरभ्य एव अत्र व्याख्यानं दृश्यते तदपि अत्र अस्मिन् श्लोके शाङ्करभाष्यं महत् वर्तते महत् बृहत् वर्तते वस्तुतः the agenda for next session is we'll try to get the sankshepa of Shankara Bhashyam and why this is important is there are few things that we need to know here that talks about a bit of Advaita Siddhanta and that is the foundation to understand the forthcoming shlokas from the perspective of Shankara. So to understand that there is some basic foundation is needed. So that is something little bit about the Advaita comes in there. So that we need to know. So we'll be able to understand better the upcoming shlokas. And there is a Sankshepa. He also gives talks about few things that we'll talk about in the next session. So the agenda for the next one is we'll talk about the Shankara Bhashyam for 210 shloka. And then we will start with the 211, that is actual Krishna Upadesha. Thank you for watching this video. If you have any feedback or suggestions, you can fill in the feedback form in the description. If you have any comments or if you have any questions, you can post them in the comment section below. If you like this session, like this video and share this video with your friends and interested people. And please subscribe to this channel Sanskrit.today to watch more videos like this. धन्यवादः वयं पुनः मिलिष्यामः